श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणामाचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्च कीटानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये तानि बोध त्वजोत्तमं नायकाः मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सौमदत्तिश्च चैव च अन्ये च बहवः शूरा मदर्थ त्यक्तजीवता नानाशस्त्रपहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्मेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जन्यहर्षं कुरु वृद्धपितामह सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पनवानकगोमुखा सहसैवाभ्यहन्यन्तः सशब्दस्तु मुलोऽभवत् ततः श्वेतेर्हरे मुक्ते महती स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यो शङ्खौ प्रदह्मतु पाञ्चजन्यं ऋषिकेषु देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मविकौदर अनन्तविजयभ्राज कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोष मणिपुष्पकौ काशीश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मौ पृथक् पृथक् सघोषोदातराष्ट्राणां हृदयानि वयादयन् नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपित्वा च प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमहमीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामीर्षित यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यस्मिन् रणसमुद्यमे योत्स्यामाना न वेक्षेऽहं य
तेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति। तत्र पश्यन्तीतान् पार्थ पितॄन् पितामहः आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्ततान् श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्तीरमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्थिते हस्तात् व्यक्चैव परिदह्यते न च शक्नोम्यवस्थातुं ब्रह्मतीव च मे मनः। निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्यं गोविन्द किं भोगैर्जीविते वा। येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च। आचार्या पितरा पुत्रास्थितैव च पितामहा मातुलान् श्वशुरा पौत्राश्यालान् सम्बन्धिनस्तदा। एतानः हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते। निहत्य धार्तराष्ट्रान् का प्रीतिः स्याज्जनार्दन श्रयेदस्मान् हत्वेतानाततायिनः। तस्मान्नार्हा वयं हन्तु धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनं स्याम माधव। यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न यमस्यभिः पापादस्मान्निवर्तितुः कुलक्षयकृतं दोषं प्रेपश्यद्भिर्जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मे नष्टे कुलं कृत्स्न मदद्भुर्भिर्भवादरः। अधर्माभिवात् कृत्स्न प्रदुष्यन्ति कुलस्त्रीषु दुष्टाशुवाश्रेय जायते वर्णसंकरः। संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रिया। दोषरेते कुलग्राणां वर्णसंकरपादकैः उत्साद्यन्ते च जातिधर्मो कुलत्रय
माश्च शाश्वता उत्सन्कुलधर्माणां मनुष्याणां जनार्दन नरकेऽनियतं वासो भवत्येत्यनुशुश्रमः अहो बत महत्पापं कर्तुं व्यवसिता व्ययं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यते यादीमामप्रतीकारमशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्त्युस्तन्मे क्षेमतरं भवेत्। सञ्जय उवाच एवमुक्त्वार्जुन सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् आश्रुपूर्णाकुलेक्षणं विषीदन्तं विदं वाक्यम् उवच मधुसूदनं। श्रीभगवानुवाच कुतस्त्वाकश्मलं इदं विषमे समुपस्थितम् अनार्याजुष्टम् अश्वर्ग्यम् अकीर्तिकरम् अर्जुनम् क्लैब्यं मास्मा गमा पार्थ नैतत्त्वायुपापद्यते क्षुद्रं हृदया दौर्बल्यं त्यक्त्योत्तिष्ठा परन्तपाम्। अर्जुन उवाच कथं भीष्ममहं शङ्के द्रोणं च मधुसूदनाम् इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदना गुरुना हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमापिह लोके हत्वा कमांस्तु गुरुनिहैव भुञ्जीया भोगन् रुधिरा प्रदिग्धान् न चैतद्विद्मां कतरन्नो गरीयो यद्वा जयेम यदीव नो जयेयु यन्येवम् अत्वना जिजीविषास्मस्ते वष्टितः प्रमुखे दार्तराष्ट्रः कार्पण्यदोषोपहत स्वभावा पृच्छामि त्वं धर्मसम्मुद्धचेतः यश्रेयास्यान् निश्चितं ब्रूहि तन्मे शिष्यतेऽहं साधिमां त्वं प्रपन्नं नहि प्रपश्यामि ममापनुद्यात् यच्छोकम् उच्चोषणम् इन्द्रियाणाम् अपाप्य भूमा वशापत्नं हृदं राज्यं शूराणम् अपि चाधिपत्यं। सञ्जय उवाच एवं युक्त्वा ऋषिकेशं गुदाकेशां परन्तपां न योत्स्या इति गोविन्दं युक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्नैव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचम्। श्रीभगवानुवाच अशोष्यान् अन्वशोषं त्वं प्रज्ञावादांश्च भाषसे गतासुन् अगतासुंश्च नानुशोषन्ति पण्डितः न ते न त्वीवाहं जातु नाशं न त्वं मे
जनाधिपः न चैवानां भविष्यामः सर्वे वयम् अतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरा प्राप्तिर्धीरस्तत्र न मुह्यति मत्रास्परस्तु कौन्तेय सितोस्नाद् सुखदुःखदः अगामां पापायिनो नित्यस्त्यं तं तितिक्षस्व भारत यं हीना व्यतयन्त्येते पुरुषार्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नाशतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽंसस्त्वनयोस्त्वत्तदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशम् अव्ययस्य यस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहं नित्यस्योक्ता शारीरिणः अनाशीनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेति अन्तरं यश्च चैनं मन्यते अतम् उभौ तौ न विजानीतो नायम् अन्ति न अन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणो न अन्यते अन्यमाने शारीरे विदा विनाशिनं नित्यं यः एनम् अजम् अव्ययं कथं सा पुरुषा पार्थ कं गाथायति हन्तिकम् वांशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शारीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं चिन्तन्ति शास्त्राणि नैनं दहाति पावकः न चानं क्लेदयन्त्यापो न शोष्यति मारुतः अच्छेद्यो यमादायो यमक्लेद्यो शोष्य इव च नित्या सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयं अविकार्योऽयम् उच्यते तस्माद् एवं विदित्वैनं नानुशोषितमर्हसि हता चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोषितमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् हर्येर्ते न त्वं शोषितं हर्हसि अव्यक्तादीनि भूतानि व्यक्त्या मद्यानि भारतम् अव्यक्ता निधनन्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चित् एनम् आश्चर्यवद् वदति तथैव चान्यम् आश्चर्यवच्चैनम् अन्यशृणोति श्रुत्वा प्येनं वेदन चैव कश्चित् देहि नित्यम् अवाद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितं हर्हसि स्वधर्मम् अपि चावीक्ष्य न विकम्पितुं हर्हसि धर्म्यादि चेर्योन्यत् क्षत्रियस्य न विद्यते यद्राच्याय चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनं क्षत्रिया पार्थ लभन्ते युद्धमिदृशम् अथ चेत्त्वम् इमं धार्म्यं सङ्ग्रमं न करिष्यसि तथा स्वधर्मं कीर्तिं च हितं हित्वा पापम् अवाप्यसि अकीर्तिं चापि भूतानि कथा इष्यन्ति ते व्ययं स्वाभविष्टस्य चाकीर्तिर्मरानद् अतिरिच्यते
भयाद्रनाद् उपारन्तं मांस्यन्ति त्वं महारथः ईशं च त्वं बहुमतो भूत्वा यस्यसि लगावम् अवाच्यं वादंश्च बहून् वदिष्यन्ति तथा हितः निन्दन्तस्तव तव सामर्थ्यं ततो दुःखातरं नु किं हतो वा प्राप्यसि स्वर्गं जित्वा वां भोग्यस्य महीं तस्माद् उत्तिष्ठ कौन्तेय युधायां कृतनिश्चयां सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युधाय युध्यस्व नैवं पापम् अवस्यसि ये सा ते विहिता सङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्ते यया पार्तां कर्मा बन्धं प्रहस्यसि नेहा विक्रमन् मनाशोस्ति प्रत्यावायो न विद्यते स्वल्पा अप्यस्य धर्मस्य त्रयते महतो भयात् व्यवसायत्मिका एकः कुरु नन्दनां बहुशका हैनन्तश्च बुधयो व्यवसायिनम् यम् इमं पुष्पितं वाचं प्रपद्यन्त्या विपश्चितः वेदवादारता पार्ता नन्द्यत् अष्टितवादिनः कामात्मानः स्वर्गापरा जन्म कर्मा फलप्रदं क्रियाविशेष बहुलं भोगैश्वर्या गतिं प्रति भोगैश्वर्या प्रशक्तानं तया पृता चेतसं व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्या विषया वेदा निष्तैर्गुण्या भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थम् उदापाने सर्वथा सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्माणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गोऽस्त्वकर्मणि योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्धौ समो भूत्वा समत्वं योगमुच्यते दुरेन हैवरं कर्म बुद्धियोगधनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणं फल एतव बुद्धियुक्तो जहातीत उभे सुकृता दुष्कृते तस्माद् युगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्ता पदं गच्छन्तनामयम् यदा ते मोहकालीलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं स्तोताव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थयति निश्चला समाधावचला बुद्धिस्तदा मवाप्यसि अर्जुन उवाच स्थिता प्रज्ञश्च का भाषा समादिष्टस्य केशव स्थिता दीर्घिं प्रभासेतां किमातिष्ठा व्रजेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामं सर्वान् पार्थामनोगतान् आत्मन्येवात्मना तुष्टा स्थिता प्रज्ञस्ततुं तदोच्यते दुःखेस्मनुद्विग्नमानः सुखेषु विगतस्पृह वीतरागा भया क्रोधा स्थिता धीर्मुनिरुच्यते
य सर्वत्र नाभिस्नेहस्तत्तां प्राप्य शुभं नाभिनन्दन्ति नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठितां यदा संहारते चायं कृमोन्गानीव सर्वसः द्रियर्तेभ्यास् तस्य प्रज्ञा प्रतिष्ठितां विषया विनिवर्तन्ते निराहारस्य देहिनां राजवर्जं रसोऽप्यास्या परं दृष्ट्वा निवर्तते यततो हैपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमातीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्ता अस्थितमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयन् पुंसः सङ्गस्तेषु पजायते सङ्गात् सञ्जयते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहात् स्मृतिविभ्रमः स्मृतिब्रह्मासद् बुद्धिनाशात् प्रणश्यति रागद्वेषावियुक्तस्य वियुक्तैस्तु विषयन् इन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हनिरस्योपजायते प्रसन्ना चेतसो हैषु बुद्धि पर्यावष्टि तते नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न चाभां वयाता शान्ति कुतः सुखम् इन्द्रियाणं हि चरतं यान् मनोनु विधीयते तदास्या हरति प्रज्ञं वायुर्नावम् इवाम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठितः या निशा सर्वभूतानां तस्यं जागर्ति संयमी यस्यं जागृति भूतानि सा निशा पश्यन्तो मुने अपूर्या मानम् अचला प्रतिष्ठं समुद्रम् प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वेषा शान्तिम् आप्नोतीनां कामाकामी विहाय कामान्या सर्वान् पुमांश्चरति निःस्पृह निर्ममो निरहङ्कारा स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्तां नैनं प्राप्य विमुह्यति स्थित्वश्यम् अन्तकालेऽपि ब्रह्मा निर्वाणं वानमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुनसंवादे संज्ञयोगो नाम तृतीयोऽध्यायः हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि यस्यैव मे तदेकं वद निश्चिन्त्य येन श्रेयोऽहम् अपुण्ययम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा
प्रोक्ता मया नघ ज्ञानयोगेन संख्यानं कर्मयोगेन योगिनां न कर्मणम् नैषार्म्यं पुरुषोत्तस्नुते न च सन्न्यस्तिः एव सिद्धिं समाधिगच्छति नहि कश्चित् क्षणमपि जातु तिष्ठत् कर्मकृत् कर्यातिहैव स कर्म सर्वप्रकृतिर्जैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार उच्यते यस्त्विन्द्रियाणि मनसा नियम्य रभतेऽर्जुन कर्मेन्द्रिये लोभ शिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः यत्र अपि चाटे न वसित् अकर्मणः यज्ञात् कर्मणो नैद्रा लोकोऽयं कर्मबन्धनः तं कर्म कौन्तेय मुत्सङ्गः समाचर सयाज्ञा प्रजाहि स्थित्वा पुरोवाच प्रजापति अनेन प्रसविष्यन्वम् एषो वो स्थिविष्टः कमादुक् देवं भवन्तानेन ते देव भवयान्तु परस्परं भवायन्त श्रेय परम् अवाप्स्यते इस्तं भोगं हि वोढैव दास्यन्ते यज्ञभावित तैर्दत्तन् अप्रदायो यो भुक्ते स्तेन वस यज्ञाशान्तो मुच्यन्ते सर्वकिल्बिष भुञ्जन्ते त्वपापे मकरनत अनदा भवन्ति भूतानि पर्जन्यद् अनसम्भव यज्ञात् भवति कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षं समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अगायोरिन्द्रियारामो मोघं पाठ स जीवति स्त्वात्मरतिरेव आत्मतृप्तश्च आत्मन्येव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेर्नार्थो न कृतेर्नेह कश्चन न चास्य सर्वभूतेषु कश्चित् श्रेयः तस्मात् असक्तः सततं कार्यं कर्म समाचर असक्तो हरिचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् अस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः ततदेवेतरो जनः सा यत्प्रणानं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि हयं न वर्तेयं यातो कर्मण्यतन्द्रितः मम वर्तं न वर्तन्ते मनुष्य पार्थ सर्वशः
कुंसिदेयुरिमे लोका नाकुर्यं कर्म चेदहं शङ्करस्य च कर्तास्य मुपाहन्यम् इमं प्रजः सक्ता कर्माम्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तस्लोकसङ्ग्रहं न बुद्धि भेदव्यनेत ज्ञानं कर्मसङ्गिनां योषयेत् सर्वकर्माणि विद्वां युक्ता समाचरन् क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारा विमूढात्मा कर्तहम् इति मन्यते तत्विटु तु महाबाहो गुणकर्मा विभागयो गुणगुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णा विदुमण्डान् कृष्णभिन्नान् विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसः निराशैर्निर्ममो भूत्वा युध्यस्व विकटज्वरः इमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तो मुच्यन्तेऽपि कर्मभिः ये तदाभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानाविमूढांस्तान् तन्विद्धि न तदेतसः सद्रसं चेतते स्वास्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियास्येन्द्रियस्यार्थ रागद्वेषौ व्यवस्थितौ तयोर्नावसम् आगच्छैतौ हस्य परिपन्थिनौ श्रयान् स्वधर्मो विगुणः परधर्माचनुष्ठितात् स्वधर्मे निदं श्रेय परधर्मो भवः अर्जुन उवाच अटाकेन प्रयुक्तोऽयं पापं झरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलात् एव नियोजितः भगवान् उवाच काम एष क्रोध एष रजो गुणः समुद्भवः महासङ्गो शानु महापाप्ना विद्येन ऐहवैरिणा धूमेन व्रियते वानिर्यथा दर्शो मलेन च यतो बेनावृतो गर्भस्तथा तेनेदम् आवृतं ज्ञान एतेन ज्ञानिनो नित्यवैरिणां कामरूपेण कौन्तेय दुष्प्रदेलनलेन च इन्द्रियाणि मनो बुद्धिरध्यस्याधिष्ठानमुच्यते एते विमोहयस्ते यस्य ज्ञानम् अवृतदेहिनां तत्स्थम् इन्द्रियाणादौ नियम्य भरतर्षभ पापमानं प्रजहिहैनं ज्ञानशानशम् इन्द्रियाणि पत्यायुरिन्द्रियेभ्यः परं मनसो बुद्धि यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्धा सप्ताद्यात्मानः जाहि महाबाहो कामरूपे दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् श्रीकृष्ण कौन सा वाला अध्याय करते?
चैप्टर 4 5 से करूं क्या मैं? हाँ 5 में कर लेती हूँ, 5 के बाद जो भी बोलेंगे, ठीक है? 5 मिनट काम कर लो, ठीक अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्वे एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्मया ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुत्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽपि एते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनम् नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे
कर्मजान् विद्धि तान् सर्वान् नैवं ज्ञात्वा विमुक्ष्यसे। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् श्रेयान् द्रव्यमयादज्ञा ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदिक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। यतेदांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धकालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगं संन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। न तस्मादज्ञानसम्भूतं विजितं ज्ञानासीनात्मनः। चित्त्वेनं संशयं योगमातिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीताथ पंचमोऽध्यायः। अर्जुन वाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तस्योस्तु संन्यासात् कर्मयोगो विशिष्यते। ध्येयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बाल प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्। यत्साङ्ख्यै प्राप्यते स्नानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति च पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तो मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववेत्। पश्यन् शृण्वन् स्पृशन् चिङ्क्रन् नश्न गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गुह्यन् नुन्मीषनपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्तीति धारयन् ब्रह्मण्यादाय कर्माणि शङ्कं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्यपत्रविमाम्भसा कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति शक्तं त्यक्त्वात्मशुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशि न द्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं
कृतं विभुम् अज्ञानेनावृतं जानन्ति न मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नाशीतमात्मनः तेषामदित्यवज्ञानं प्रकाशयति तत्परं तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिधिर्तु निर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनीचैव स्वपाके च पण्डिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहस्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मस्पर्शेष्व सक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्ष्यमश्नुते ये हि संस्पर्शा भोगा दुःखयोनय एव ते आदन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यसोढुं प्रकाशरीरविमोक्षणात् कामक्रोधो भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषाः क्षीणत्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाहाश्यं शश चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिमोक्षपरायणः विगतेच्छाभयक्रोधो स य सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं शूरुदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे नमः हरे नमः। नेक्स्ट भी पढ़ दे क्या? Yes, ma'am. Shri Krishna. Om Shri. Thank you. Om Shri Krishna Parabrahmane Namaha. Srimad-Bhagavad-Gita अथ षष्ठोऽध्यायः. षष्ठोऽध्याय, right, ma'am? Now, ma'am. षष्ठोऽध्याय, right, ma'am? ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन।
आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु यथा मानावमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्म काञ्चनः सुहृन्मात्रा युदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सन्ततम् आत्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराशीरिपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युत्रिचं नातिनीचं चैलाजिनकुशोत्तरये तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्च नवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जते योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चल तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगः वियोगं योगसंज्ञितं स निश्चयेन योक्तव्य योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् अशेषतः मनसैवेन्द्रियाग्रामं
विनियम्य समन्ततः शनैश्शनैरुपमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितं स्थिरान् चञ्चलं हि मनः कृष्ण प्रमादि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयत्माना योगः दुष्प्राप इति मे मतिः वश्यात्मा तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेत योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कश्चिन्नो भयविभ्रष्टः छिन्नाभ्रवमिनश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पतिः एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यसंशयस्नास्यस्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामृत विनाशन्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उहित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम्
तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच राइट मैम करेक्ट मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यति तच्छृणु ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यदपि सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिस्तदा अपरेयमितत्स्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि उपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चित् धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मयि मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा माययापहृतज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरत्यागी ज्ञानी च भरतर्षभा तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वयित्मात्मा मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्मैस्मैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः मामव्ययमनुत्तमं नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढो यां नाभिजानाति लोको मामजमव्ययम्
वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरि ओं तत्सत् Thank you, ma'am. Thank you so much. Raksha aunty. Raksha aunty. हाँ, जय श्री कृष्ण. कैमरा ऑन. नमः. अथ अष्टमोऽध्यायः. अर्जुन उवाच किम तद्ब्रह्म किं मध्य आत्ममं किं कर्म पुरुषोत्तम अधिभूतमच्च किं प्रोक्तम अधिदैवतं किमुच्यते अधियज्ञः कथं कोत्र देहस्मिनं मधुसूदन प्रयाणकाले च कथं मयोऽसिनि यातमभिः श्री भगवान उवाच अक्षरं ब्रह्म परमं स्वभाव धयात्मनमुच्यते भूतभावेद भवकारो विसर्गः कर्मसन्निहितः अधिभूतमक्षरो भावः पुरुषश्च अधिदैवतम् अधियज्ञो हवेमात्र देहभूतां वर यज्ञ अनन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति न यत्र संशयः यं यं व्यापि स्मरभावं त्यज्यते ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भाव भावितः तस्मात् तसर्वेषु कालेषु मामानुस्मर युद्ध च मयर्पितो मनोबुद्धिर् मामेवैष्य यसंशय अभ्यासो योगे युक्तेन चेतसनां या गामिनां परमं पुरुषं दिव्यं याति पार्थानुचिन्तयतं कविं पुराणम् अनुशासितरम् अनोरण यां समन्यु स्मरन् यद्देह सर्वस्य धातारं चिन्तय रूपम् आदित्यवर्ण तमसः परसतात् प्रयाणकाले मनसाचलेन भुक्तया युक्तो योगबलेनचैव ध्रुवमध्ये प्राणभावेशय सम्यक् सतमपरं पुरुषमपैति दिव्यं यदक्षरं वेदविदो वदन्ति विनाशन्ति यद्यतयो वितरागः यादि च छन्नो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्य सर्वद्वाराणि संयम मनो हृदय विरुद्ध च मधुना धायत मनः प्राणं स्थिनो योगधारणम् अमोतीयेकाक्षरं ब्रह्म व्याहरनाम मनुस्मरन् यः प्रयाति तजन् देहं स याति परमां गतिम् अनन्यचेताः सततयो माम स्मरति नित्यंशयः तत्सयाः सुलभ पार्थनित्ययुक्तस्य योगिनः मामुपेतेय पुनर्जन्म दुःखाशलायां शाश्वतं नापनुनवति महात्मानः
समसिद्धं परमात्मनकतः ब्रह्मभुवनालः लोकः पुनरावर्तिनो अर्जुनः मामुपेत्यय तु कौन्तेय पुनराजन्म न विद्यते सहस्रयुगपर्यन्त महर्दय ब्रह्मणो विदुः रात्रिं युग सह स्नातं ते होरात्र विदो जनाः अवयकाद्य व्यक्तः सर्वाः प्रभवन्तयो हार्गमे रात्र्यगम्ये प्रलयन्ते तत्रो व्याव्यकते संगके भूतग्राहमस्य एवायं भूत्वा प्रलीयते रात्र्यगम्ये वशः पार्थ प्रभवतय रागम्ये परस्तस्मात् भवन्तयो व्यक्तात् सनातनः यः स वेषु भूतेषु नशयन्तुषु विनाशयति अव्यक्तोक्षर यत्तु तस मामुह प्रमां गतिं यं प्रायं न निवदन्ते तद्धाम परमं पुरुषः सः परः पार्थ भक्ताया लभयत्स तत्त्वनान्यया यस्यानान्तः स्थानि भूतानि येन सर्वमिदं तमच यत्र काले त्वना वृत्तिं चैव योगिनः प्रयान्ति यान्ति तमकालं वक्ष्यामि भरतवर्षस अग्निज्योतिरः शुक्लः क्षणामासाः उत्तरायण तत्र प्रयाति गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रि स तथा कृष्णः क्षणमासीय दक्षिणायनम तत्र चन्द्रमनसं ज्योतिरायोगी प्राय निवर्तन्ते शुक्ल कृष्ण गति होने जगत शाश्वते एकाय यातनान वृत्तमागम्याय वर्तते पुनरो नैनी श्रुति पार्थ जानयोगी मुहर्ति किश्चन तस्मात् तस वर्षु कालेषु योगयुक्तो भावार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यकालं प्रदिष्टम् अतयोति तत्स विदं वेदति योगी परं स्थानमुपेति चाद्यम् ओम तत्स इति भगवान गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अक्षर ब्रह्म योगे नमो अष्टो अध्यायः ओम हरि ओम तत्स हरि ओम तत्स। थैंक यू आंटी। ठीक पढ़ा क्या? हाँ हाँ अच्छा पढ़े। अथ नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षा वगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धाना पुरुषा धर्मस्यास्य परन्तप अप्राप्यमं निवर्तन्ते मृत्युसंसार वर्तमनि मया तत्तमिदं सर्वं जगद्व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमीश्वरं भूतभृन्न च भूतेषु ममात्मा बुद्धिभावन यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि त्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामकं कल्पक्षेपुन्ति पुनस्तानि कल्पादौ विसृजाम्यहम्
प्रकृतिं स्वाम वष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नमवशं प्रकृतेः वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय वदासीनमसक्तः तेषु कर्मसु मय्याध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्वि परिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितः परं भावमजानन्तो मम भूतमहेश्वरं मोघाशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रितः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्त्यन्यन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यत्तन्तश्च दृढव्रतः नमस्यतश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञ स्वदाहमहमौषधं मन्त्रोऽहं नाहमेवाज्यमहमग्निरहं हुतं पिताहमस्य जगतो माता दाता पितामहः वैद्यं पवित्रमोङ्कार ऋत्सामयजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृत् प्रभव प्रलय स्थानं निधानं बीजमव्ययं तपाम्यहमहं वर्षं निगृह्णाम्युत्स्त्रिसा जामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपा भूतपापा यज्ञे दृष्ट्वा सर्वगतिं प्रथातेन ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा सर्वगलोकं विशालं क्षिण्णे पुण्ये मर्त्यलोकं विशन्ति एवं त्रिः धर्ममनो प्रपन्नां गतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये देवता भक्ता यजन्त श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेद्गातश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन्यानि पितृव्रतः भूतानि
नीयानि भूतेजयानि यान्ति मध्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरीतमश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यच्छुषि ददासि यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः योक्तामा विमुक्तो मामुपेष्यसि सम्मोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रिय ये भुजान्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदूराचारो भजते मामनन्यभाक् साधुरेव समन्तव्य व्यवसितो हि स क्षिप्रं भवति धर्मात्मा शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यत मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः श्रेयो वेश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैष्यसि युक्तैव वमात्मानं मत्परयायनः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्यं योगो नाम नवमोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। मैं कौन सा पढ़ूं? एक मिनट मम्मी, बीना भाभी आप पढ़ेंगे चैप्टर 10? बीना भाभी हाँ ठीक है, हाँ पढ़ते हैं। आप पढ़ेंगे? ठीक है वो मम्मी। पप्पू बोल रहा था 15 वाला पढ़ेगा। नहीं 15 दूसरे पढ़ रहे हैं, आप 14 पढ़ सकते हो मम्मी। ठीक है। बीना भाभी आप स्टार्ट करिए 10वां अध्याय। और लास्ट 8वां कभी पढ़ूं? हाँ ठीक है। 14, 18, 2 ना। हाँ हाँ आप 14 पर झनकू पप्पू पढ़ लेगा, 18 मैं पढ़ लूंगी। ठीक है। बीना भाभी स्टार्ट करिए। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 10मो अध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकामया न मे विदुसुरगणा प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानं सम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभ्यमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे
चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजाः एतान् विभूतिं योगञ्च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशय अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चिता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन् तमः नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वामृषय सर्वे देवर्षि नारदस्तथा असीतो देवलो व्यास सर्वमेतदृढं मन्ये जन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवः स्वयमेवात्मनात्मानं वेत्तं पुरुषोत्तमं भूताभावन भूतेश देवदेव जगत्पते वक्तुर्महर्ष्य शेषेण दिव्याह्यात्म विभूतयः याभिर्विभूतिर्विलोकानान् लोकान् इमां स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च स्वभावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि ऋण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यायात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादेश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णु ज्योतिषां रविरं शुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतसा रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वशूनां पावक चास्मि वीरुशेखरीणामहम् पुरोदशां च मुख्यं मा विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागर महर्षीणां भृगुरहं गिरामस्मेकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथ सिद्धानां कपिलो उच्चैश्रव समाश्वानां विद्धि मृतो भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपदीपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् व्रजनश्चास्मि कन्दर्प सर्पानामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमसंयमतामहं
प्रह्लादाश्चास्मि दैत्यानां कालं कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनपवतामस्मि रामशस्त्रवृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रवदमतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्ष्यकालो धाताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृति क्षमा बृहत् साम तथा सान्मां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः दूतैः छलयतामस्मि तेजस्तेजस्विनामहं जयोष्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामपहयहं व्यास कवीनामूषणा कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छन्त्वं मम तेजोशम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टव्याहमिदं कृष्णम् एकांशेन स्थितो जगत्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम 10मोऽध्यायः। हरे नमः हरे नमः। थैंक यू भाभी। सुधा भाभी 11वां अध्याय। हाँ जी क्या जय श्री कृष्णा। जय श्री सबको जन्माष्टमी की बहुत बहुत बधाई हो। बहुत बहुत बधाइयाँ। एक निकाल दो। हाँ जी। सबको बधाई, सबको बहुत बहुत बधाई। जन्माष्टमी नमः। अथ एकादशोऽध्याय। अर्जुन उवाच मदनुग्राय परमं गुह्यमध्यात्मसंजितं यत् योक्तं यचस्तेन मोऽयं विगतो मम भवाप्यो हि भूतानां श्रुतो विस्तरसो मया त्वत्तः कमलपत्राक्ष महात्म्यपि चाव्ययम् एवमेतत् यथा तत् त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मनसि यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवान उवाच पश्य मे पार्थरूपाणि शतसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादितान् वैश्वान् रुद्रान् अश्विनो मरुतस्तथा बहूनि दृष्टुपूर्वाणि पश्चाश्चर्याणि भारत। थोड़ा गला बैठा ना, थोड़ा प्रॉब्लम हो रहा है। एकस्तं जगत् कृष्णं पश्चात् सचराचरं मम देहे गुडाकेश यच्चान्य द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुं
मनेनेव चक्षुषा दिव्यं ददामि ते चक्षुं पश्य मे योगमेश्वरं। संजय वाच एवं मुक्ता ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमेश्वरम्। अनेक वक्त्रनयनम् अनेकाद्भुत दर्शनम् अनेक दिव्याभरणं दिव्यानेको यथा युधम् दिव्यामालम्बरधरं दिव्यागन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं। दिव्य सूर्यसहस्रस्य भवेद् युगे प्रदुत्थिता यदि भासदृश्य सा साद्भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेक कथा अपश्यद् देवदेवस्य शरीरे पाण्डवस्तदा ततः स विषयम् इष्टो हृष्टरोमा धनञ्जय प्रणमे शिष्या देवं कृतांजलि भाषत। अर्जुन वाच पश्यामि देवांस्तव देव देवे सर्वांस्तथा भूत विशेष संगान रमामि निशंकं नास्नस्त विशंच सर्वानुर्गांश दिव्यान् अनेक बाहूदरवक्त्र नेत्रं पश्यामि त्वं सर्वतोऽनन्त रूपम् नान्तं न मध्यं न पुनस्त्वादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दूरनिरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्यश्वासतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्मनन्तवीर्य मनन्त बाहुं शशि सूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिवोरिदमन्तरं हि व्याप्तं तवेकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रवर्तितं महात्मन्। अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीता प्रज्वल्यो गुणन्ति स्वस्ति इत्युक्ता महर्षिसिद्धसङ्गा त्वन्ति त्वां स्तोति विपुष्कलाभि रुद्रादित्या वसो ये च साध्या विश्वेश्विनो मरुतस्य चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा विशन्ति त्वां विस्मताश्चैव सर्वे। रूपं महते भवक्त्रनेत्रं महाभावो बहुबाहुरुपादं बहुधरं बहुदष्टाकरालं दृष्ट्वा लोका प्रविथतास्तथाहं नभःस्पृशं दीप्तमनेकवर्णं व्याप्तताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रविथान्तरात्मा तृप्तिं न विन्दामि शमं च विष्णो दष्टाकरालानि च ते मुखानि दृष्टेव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास। अमी च पाणी तिकडे बघा प्रशांत पाणी अमी च त्वां दृष्टिराष्ट्रस्य पुत्रा सर्वे सहैवावनिविन् अमी च त्वां दृष्टिराष्ट्रस्य पुत्रा सर्वे स्वभावनि पालसंगे भीष्मो द्रोणसुतपुत्रस्तथासो ससामध्येरपि योधमुखे वक्त्राणि ते त्वरमाणा विसन्ति दष्टाकरालानि भयानकानि केचित् लग्नागसानन्तरेषु सन्दृश्यन्ते शूर्णिरतेरुतमाङ्गे यथा नदीनां बहुना बहुअम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा त्वामि नरलोकवीरा विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्त्वापि वक्त्राणि समृद्धवेगा तेलीहर्षे ग्रस्यमानः समन्तान् लोकान् स्मग्रान् वदनेर्ज्वलदवि तेजोभिराय पूर्य जगत् समग्रं भासस्वग्रा प्रतपन्ति विष्णु आख्यायि मे को भवानुग्रहरूपो नमोऽस्तु ते देववर प्रसीद
विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तं। श्री भगवान उवाच लोकोऽस्मि लोकक्षय कृत्य प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। तेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधा। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन् भुङ्क्ष्व राज्यं समृद्धं। मयैवेति नियता प्रमेव निमित्तमात्रं भव सव्यसाचिन्। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यापि योधवीरान् मया तास्तं जयिमावतिष्ठा युधस्य चेतासि रणे सपत्नान्। सञ्जयवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेप मानकृति नमस्कृत्वा भूयः कृष्णं सगद्गदं भीतभीता प्रणम्य। अर्जुन वाच स्थाने ऋषिकेश तव प्रकृत्या जगत् प्रहस्यत् राजते च रक्षांसि वित्तानि दिशो द्रवन्ति सर्वे नमस्यन्ति च शीदृशङ्गा। कस्माच्च तेन नमेन महात्मन् गरीयस्य ब्रह्मणोपयादिकर्त्रे अनंत देवेश जगन्निवास तमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं। वेदांसि वेदं च परं च धाम त्वया ततं विश्वमनन्तरूपं। वायुर्यमोऽग्निर्वरुणः शशाङ्क प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्ते तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते। नमः पुष्टादत्पुष्टस्ते नमोऽस्तु ते सर्वतेव सर्व। अनन्तवीर्यामित्रिक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्व। सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणेन वापि यच्चावहासात्मसात्कृतोषि विहार शय्यासन भोजनेषु एको त्वाप्यच्युत स्मर्थं तत्क्षामे त्वामहं प्रमेयं पितासि लोकस्य चराचरस्य तमस्य पूजनस्य गुरुर्गरीयान् न त्वत्समो सत्यवैदिक कुतोऽन्यो लोकत्रयस्य प्रतिम प्रभाव। तस्मात् प्रणमय प्रणिधाय कायं प्रसादे त्वामहमीशमीडं। पितेव पुत्रस्य सखेव सखौ प्रिय प्रियायान् हसिदेव सोढुम्। अदृष्टपूर्वं हृतोऽस्मि दृष्ट्वा भयं च प्रवर्तितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विश्वमूर्ते। श्री भगवान उवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टुमिच्छम् न द्रष्टुपूर्वम्। तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टुपूर्वं। न वेदयज्ञाध्ययनेन दानेन च क्रियाभिन् तपोभिरुग्रे एवं रूप शक्य अहं निर्लोके द्रष्टु तदनेन कुरु प्रवीर। मया ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदं व्यपेतभिप्रीतमना पुनस्त्वं तदेव मे रूपमिदं तपस्य। संजय वाच इतर्जनं वासुदेवस्य तथोक्त्वा स्वकं रूपं दृश्यामाश्च भूय आश्वासयामाश्च च भीतमेनं भूत्वा पुनः सौभ्य वपुर्महात्मा। अर्जुन वाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः
सचेता प्रकृतिं गतः। श्री भगवान उवाच सुदुर्दस्मिदं रूपं दृष्टवान् श्रियन् मम देवापश्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। अहं वेदेन तपसा न दानेन न चेजया शक्य एव विदो द्रष्टुं दृष्टवान् श्री मां यथा भक्त्वा त्वनया शक्य अहम् अहेमं विविधो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्त संवर्जित निर्वेद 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 सर्वभूतेषु य समामेति पांडव। ओम तत्सदिति श्रीमद् भगवद गीता स्वप्नसु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशो अध्याय। थैंक यू भाभी, थैंक यू सो मच। 16वां अध्याय पढ़ूंगा ना दीदी? हाँ, बाद में 13वां अध्याय आप पढ़ेंगे। 13वां? हाँ ओके दीदी, ठीक है। जय श्री कृष्ण। जय श्री कृष्ण। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये मुक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषां व्यक्तचेतसा अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो ममिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् त्यागाच्छन्तिरनन्तरम् अदष्टा सर्वभूतानां मित्रकरुण एव च निर्ममोऽहङ्कारः समुदखसखक्षमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिर्मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकानो द्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो स च मे प्रियः अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः
यो निरिष्यति न द्वेष्टि न शोचति न काङ्क्षतः शुभाशुभपरित्यागी भक्तिमान्य समे प्रियः समशात् शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्ट येन केनचित् अनिकेतस्थिरभक्तिर्भक्तिमान् मे प्रिय नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमा भक्तास्तेऽतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। सुधा भाभी आपका टर्न। हाँ सॉरी मैं द्वादश निकाल एक मिनट निकाल दे। हाँ 13वां ओम श्री अध्याय। नमः अथ त्रयोदशोऽध्याय श्री भगवान वाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतदो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विद् क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं तत्तज्ज्ञानं मतं मम तत्क्षेत्रं यदृक् यद्विकारी यत् यत् सचयो यत् प्रभावश्च तत् समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधे पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनिश्च्यते महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशेकं च पंचचेन्द्रियगोचरा इंद्रियाणि दशेकं च पंचचेन्द्रियगोचरा इच्छा देश सुखम दुःखम संज्ञा स्वचेतनाधीति एतत् क्षेत्रं समासेन स्वीकार उदाहृतम् अमानित्व मद वित्व अहिंसा शान्तिराजवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रह इंद्रियार्थेषु वैराग्य अहंकार एव च जन्म मृत्यु जरा व्याधि दुख दोषानुदर्शनम् असक्तिरन्यभिसंग उत्तरदारगृहादिषु नित्यं च समचित्त्व निष्ठानिष्ठोपपत्तिषु मयि चानन्य योगेन भक्तिरव्यभिचारिणी विभक्तिदेश सेवित्व मर्तिर्जन संसदि अध्यात्म ज्ञान नित्यत्वं त्वज्ञानार्थ दर्शनम् एतद् ज्ञानमिति प्रोक्तम् अज्ञानं यदुक्तन्यथा ज्ञेयम् एतत् पृच्छामि यज्ञात्वा मृतं प्रश्नते अनादिमत्परं ब्रह्म न सतत न सदुच्यते सर्वतः प्राणिपादं तत् सर्वतं प्राणिपादं तत् सर्वतो शिरोमुखं सर्वत्र श्रुतिमालोके सर्वमावृत्य तिष्ठति सर्वेन्द्रिय गुणाभ्यासं सर्वेन्द्रिय विवर्जितम् असक्तं सर्वभुक्त्यैव निर्गुणं गुणभोक्तृ च वयन्तश्च भूतानामक्षरं चरमेव च सूक्ष्मत्वात् तद् विज्ञं दूरस्थं शान्तिके च तत् अविभक्तं च भूतेषु भक्तिमिव च स्थितं भूतभर्तृ च तद्विज्ञं विष्णु प्रविष्णु च ज्योतिषामपि तज्ज्योतिष तमसः प्रमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् अति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तुं समासतः मद्भक्त इत्युज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विज्ञानादि उभावपि विक्रांश्च गुणाश्चैव विधि प्रकृतिसंभवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष दुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषं प्रकृतिस्थो हि भुङ्गते प्रकृतिजान् गुणान् कारण गुण संयुक्तस्य सदसदो निज जन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वर
तमेति चाप्युक्तो देशमिन् पुरुष पर यह एवं व्यक्ति पुरुषं प्रकृतिं च गुणे सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये तेवम जानन्त श्रुत्वा एवेभ्य उपासते तेऽपि चाति तरन्त्येव तएव मृत्युं श्रुतिपरायणा यावत् संजायते किंचित् सत्त्वं स्वरजङ्गं क्षेत्रज्ञ संयोगात् तत्तद्विधि भरतर्षभ समं सर्वेषु भूतेषु